वन्याय च कश्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च सुरथाय च नमः शूराय च अवभिन्दते च नमो वर्मिणे च वर्धने च नमो बिल्मिने च वचने च नमः श्रुताय च श्रुतसेनाय च नमो चन्द्रभ्याय च अनन्याय च नमो धृष्टवे च प्रपुरुषाय च नमो धूताय च प्रहिताय च नमो निषङ्गिणे च सुदेवते च नमस्ते क्ष्णेशवेदाय धने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च वध्याय च नमः कात्याय च लीप्याय च सूर्याय च सरस्याय च नमो नाद्याय च वैसन्ताय च गोप्याय च वट्याय च नमो वृष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः एत्रयाय च तप्याय च नमो मात्याय च प्रियाय च नमो वास्तव्याय च वास्तुपाय च हरं हर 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 कालहर कष्टहर दुःखहर दारिद्र्यहर सर्वपापहर हरं हर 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 ॐ नमः सोमाय च रुद्राय च नमस्ताम्राय च दारुणाय च नमः सिंहाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अन्त्रे च हरीयसे च नमो नमो वृक्षेभ्यो हरिकेशे शेभ्यो नमस्ताराय नमः भवे कमयो भवे च नम हिरण्याय च प्रपथ्याय च नमः किकोशलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च कृत्याय च नमस्तल्प्याय च देह्याय च नमः कात्याय च वक्परेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः भागोसव्याय च रजस्याय च नमः सृष्ट्याय च हरित्याय च नमो लोभ्याय च लभ्याय च नमः ऊर्जाय च सौम्याय च नमः पर्ण्याय च पर्णशक्याय च नमः पपुरमाणाय च भिघ्नते च नमः आघ्नते च प्रघ्नते च नमो भद्रिकेभ्यो देवानागोहृदयेभ्यो नमः विक्षेणकेभ्यो नमः विजन्मकेभ्यो नमः आनिर्हतेभ्यो नमः मे भद्गेभ्यः त्रापे अन्धसस्पते चरित्रन्येन लोहिता।